सर्वेभ्यो नमो नमः। सर्वे जनाः सुखिनो भवन्तु। इति यः अस्ति इतिहासे इत्यस्यां व्याख्यामालायां भवतां समेषां स्वागतम्। अस्याः व्याख्यामालायाः प्रथमे भागे सुन्दरकाण्डस्य प्रथमसर्गे निहिताः जीवनोपयोगिनः उपदेशाः ज्ञाताः। अधुना द्वितीयसर्गेण किं ज्ञेयम् इति पश्यामः। ससागरमनादृश्यम् अतिक्रम्य महाबलः त्रिकूटस्य तटे लङ्कां स्थितस्वस्थो ददर्शः इति आरभमाने द्वितीयसर्गे लङ्कायाः वर्णनं, तत्र प्रवेशविषये हनूमतः विचारश्च वर्णितः। अस्मात् किं ज्ञातुं शक्यते इति किञ्चित् चिन्तयामः। महान्तं सागरम् अतिक्रम्य त्रिकूटस्य तटं प्राप्तवान् हनूमान्। लङ्कायाः शोभां दृष्ट्वा विस्मितो बभूव। अहो, किमियं देवपुरी वा इति चिन्तयामास। किञ्च सागरं निरीक्ष्य महतीं पुरीं दृष्ट्वा घोरं राक्षसेन्द्रं च स्मृत्वा इयं लङ्का देवैरपि न जेतुं शक्या इति अरयः अत्र आगत्य निरर्थकाः भवेयुः। श्रीरामचन्द्रोऽपि इमां लङ्कां प्राप्य किं करिष्यति? साम दान भेद दण्डाख्यानां चतुर्णामपि उपायानाम् अवकाशः न वर्तत एव इति अनेकविधां चिन्ताम् अकुर्वन् पूर्वं स्खलितः भवति। परं समनन्तरमेव ततः स चिन्तयामास मुहूर्तं कपिकुञ्जरः गिरेशृङ्गे स्थितस्तस्मिन् रामस्याभ्युदये रतः इति नायं विचारकालः इति मनसा पराक्रमम् अवलम्ब्य यं सीतान्वेषणरूपम् अभ्युदयं निमित्तीकृत्य इहागतः तस्मिन् प्रवर्ते इति स्वस्मै निर्दिष्टे कार्ये प्रवृत्तः। अत्र अवधेयांशः कः इति चेत् यस्मिन् कस्मिंश्चित् अपि कार्ये कश्चन मनुष्यः प्रवृत्तः चेत् मध्ये तं विस्माययितुं वा भाययितुम् अनेके विषयाः जनाः वा प्रवर्तेरन्। परं तैः स्खलनं नाप्नुयात्। वस्तूनि वा जनाः भवन्तु, तेषां स्वभावः तथैव इति मनसि निधाय यत् कार्यं सम्पादयितुं यमुद्देश्यं निमित्तीकृत्य प्रवृत्तः तत्रैव दत्तचित्तः भवेत्। किञ्च यावज्जानामि वैदेहीं यदि जीवति वा न वा तत्रैव चिन्तयिष्यामि दृष्ट्वा तां जनकात्मजाम् इति वैदेही जीवति वा न वा इति यदा जानामि तदैव अग्रे कर्तव्यानि कानि इति चिन्तयिष्यामि इति कथयति। तदर्थः आदौ तां जनकात्मजां दृष्ट्वा ततः परं किं किं कर्तव्यम् इति तदनन्तरं चिन्तयिष्यामि इति वर्तमानम् अधिकृत्य एव हनूमान् आदौ अचिन्तयत्। अस्मात् महान् प्राकृतिक उपदेशः अस्मभ्यं लभ्यते, यश्च विद्वद्भिः श्लोकरूपेण सदा उद्बोध्यते। तद्यथा गतस्य शोको न कर्तव्यः, भविष्यं नैव चिन्तयेत्, वर्तमानेन कालेन वर्तिष्यन्ति विचक्षणाः इति। एवञ्च गतस्य कालस्य विषये पुनः पुनः चिन्ता न करणीया, तथैव भविष्यस्य विषयेपि। तर्हि किमुचितम् इति चेत् वर्तमानकाले वर्तनमेव वरम्। तथा च बहुविधां कल्पनां त्यक्त्वा वर्तमानकाले यद्यत् करणीयं तत्सर्वं तदा एव सम्पादनीयम्। अत एव खलु श्रूयते न कश्चिदपि जानाति किं
कस्य श्वः भविष्यति, अतः श्वः करणीयानि कुर्यात् अद्यैव बुद्धिमान् इति। यदि एवमुच्येत तर्हि कदाचित् केचन एवं पृच्छेयुः, श्वः यत् कर्तव्यं तद् अद्यैव कथं कर्तुं शक्यम् इति। न एष अर्थः अनेन पद्येन बोध्यते यत् श्वस्तनं कार्यम् अद्यैव करोतु इति। परम् आलस्यं विना सर्वं सपदि सम्पादनीयम् इत्येव बोधयति। किञ्च अग्रे यदा सीतान्वेषण उपायं चिन्तयति तदा कार्याणि केन रूपेण कर्तव्यानि इति न विनश्येत् कथं कार्यं रामस्य विदितात्मनः। भूताश्चार्ता विनश्यन्ति देशकालविरोधिताः। विक्लवं दूतमासाद्य तमः सूर्योदये यथा अर्थानर्थान्तरे बुद्धिः निश्चितापि न शोभते। घातयन्तीह कार्याणि दूताः पण्डितमानिनः इत्यादिकं ब्रुवन् कार्यसम्पादन उपायविषये अस्मभ्यं बोधयति। तद्यथा पण्डितः मुहुः विचिन्त्य कार्याणि कुर्यात्। यदर्थं कार्यारम्भः कृतः तस्यैव नाशो यथा न भवेत् तथा कार्याणि सम्पादनीयानि। अहं पण्डितोऽस्मि इति विचिन्त्य यदि सकृदेव विचार्य कार्याणि कुर्यात् तर्हि ये च अर्थाः शोभनैः उपायैः पूर्वमेव साधिताः ते अपि विनश्यन्ति। अतः पुनः पुनः विचार्य कार्याणि सम्पादनीयानि। अपि च स्वामिनः शोभनं दूतमासाद्य कार्याणि सम्पादयेयुः। यदि अविमृश्यकारिणं दूतम् आसाद्य कार्याणि कुर्युः तर्हि सः दूतः कार्याकार्ययोः विषये यजमानेन या निश्चिता बुद्धिः तस्या अपि घातकः भवेत्। अत एव हनूमान् पुनः पुनः विचार्य एते दोषाः स्वस्मिन् यथा न स्युः तथा भाव्यम् इति चिन्तयति स्म। अस्मिन् प्रसङ्गे कौटिल्याचार्याणां वचनानि स्मर्तव्यानि। तद्यथा अमात्यसम्पदोपेतो निसृष्टार्थः, पादगुणहीनः परिमितार्थः, अर्धगुणहीनः शासनहरः इति। दूताः नाम निसृष्टार्थाः, परिमितार्थाः, शासनहराः इति त्रिप्रकाराः इति। आचार्यः विश्वनाथकविराजः स्वीये साहित्यदर्पणे तृतीयपरिच्छेदे एतेषां त्रिप्रकाराणामपि दूतानां लक्षणं स्पष्टतया पद्यरूपेण विवृणोति। तद्यथा उभयोर्भावमुन्नीय स्वयं वदति चोत्तरं, सुश्लिष्टं कुरुते कार्यं निसृष्टार्थस्तु सस्मृतः। मितार्थभाषी कार्यस्य सिद्धकारी मितार्थकः, यावत् भाषितसन्देशहारः सन्देशहारकः इति। येन प्रेषितं तथा यस्य सकाशे प्रेषितं तयोः उभयोः अभिप्रायम् अवबुध्य स्वयम् उत्तरम् उक्त्वा यः शोभनरूपेण कार्यं सम्पादयति सः निसृष्टार्थः। यः परिमितम् अर्थम् उक्त्वा कार्यं सम्पादयति सः परिमितार्थः। यः केवलम् उक्तम् अर्थमेव वक्ति सः सन्देशहारकः भवति। अतः कार्यसम्पादनाय यदि दूतविधिः अस्माभिः आश्रियते तर्हि इमे विषयाः नूनं स्मर्तव्याः। यः सुष्ठु कार्यं सम्पादयेत् तमेव कार्यकरणे वा दूतविधौ नियोजयेत्। इत्थं दूतविषयेऽपि साक्षात् परम्परया च अस्मभ्यं बहु बोधयति सुन्दरकाण्डस्य अयं द्वितीयः सर्गः। धन्यवादाः।